रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजश्रीरत्नाढ्यां वन्दे भारतमातरं। नमः सर्वेभ्यः। आदौ संस्कृतसप्ताहस्य हार्दाः शुभाशयाः। अद्य वयं संस्कृतदिवसे किं किं करणीयम् इति विषये चर्चां कुर्मः। सर्वादौ वयं चिन्तयितुं शक्नुमः, अस्माकं विचारः अस्ति, अस्माकं घोषवाक्यमस्ति संस्कृतं सर्वेषाम् इति। यदि एतस्य घोषवाक्यस्य वयं सम्यक्तया विचारं कुर्मः तदा एवम् उत्तरं प्राप्तुं शक्नुमः। संस्कृतं सर्वेषाम् अर्थात् संस्कृतं मम परिवारस्य, संस्कृतं मम ग्रामस्य, संस्कृतं मम मण्डलस्य, संस्कृतं मम जनपदस्य, संस्कृतं मम प्रान्तस्य, संस्कृतं मम देशस्य, संस्कृतं मम विश्वस्य, एवं विचारं कर्तुं शक्नुमः। अतः संस्कृतकार्यं केवलम् एकस्य नास्ति। संस्कृतदिवसपालनं कश्चित् एकः करिष्यति इति न, अपि तु संस्कृतकार्यं विश्वस्य कार्यम्, अस्माकं सर्वेषां कार्यं। संस्कृतदिवसस्य पालनं कश्चित् एकः न, अपि तु सर्वे कुर्मः, सर्वैः करणीयम् एतस्य दिवसस्य पालनम्। अतः एवं क्रमे यदि आदौ चिन्तयामः, प्रथमं चिन्तनम् एवं भवितुमर्हति, संस्कृतं मम इति यत् चिन्तनमस्ति तदनुगुणं यदि वयं चिन्तयामः तदा संस्कृतं वैयक्तिकं। तर्हि वैयक्तिकरूपेण वयं संस्कृतदिवसे किं किं कुर्मः इति इदानीं चर्चां कर्तुं शक्नुमः। तर्हि प्रथमम् एवं कर्तुं शक्नुमः वयं, वैयक्तिकरूपेण मम दायित्वमस्ति संस्कृतदिवसे अहं स्वयं संस्कृतेन सर्वम् आचरणं करोमि, अर्थात् अहम् आदिनं संस्कृतेन सम्भाषणं करिष्यामि इति प्रथमम् एवं चिन्तयितुं शक्नुमः। अतः वैयक्तिकरूपेण प्रथमं कार्यम् अस्ति, स्वयम् अहं संस्कृतेन सम्भाषणं करिष्यामि। मम कार्यमस्ति अहं स्वयं संस्कृतं वदामि, अन्यान् वक्तुं प्रेरयामि। द्वितीयं, स्वयं वैयक्तिकरूपेण इतोपि किं कर्तुं शक्नुमः इत्युक्ते शुभेच्छावाक्यानां प्रचारः, उपयोगश्च वयं कर्तुं शक्नुमः। अस्माकं मित्राणि सन्ति, बान्धवाः सन्ति, उपवेशिनः प्रतिवेशिनः जनाः सन्ति, अस्माकं सहयोगिनः सन्ति, तेषां समीपं वयं सन्देशं प्रेषयामः। इदानीं दूरवाणी तु उत्तमं साधनमस्ति, तेन साधनेन वयं सर्वत्र इदानीं शुभेच्छावाक्यानां प्रचारं कर्तुं शक्नुमः, प्रसारणं कर्तुं शक्नुमः। चित्रद्वारा तस्य निर्माणं कृत्वा अपि वयं तस्य उपयोगं कर्तुं शक्नुमः। अनन्तरं यदि अस्माकं गृहे पूजागृहमस्ति अथवा समीपे मन्दिरमस्ति, तत्र गत्वा वयं संस्कृतदिवसे संस्कृतस्य उन्नतिनिमित्तम् एकं दीपं ज्वालयितुं शक्नुमः। अनन्तरं गृहे पूजागृहे वयं गीतापाठं कर्तुं शक्नुमः, स्तोत्रपाठं कर्तुं शक्नुमः। अनन्तरं संस्कृतकार्यनिमित्तं सङ्कल्पं स्वीकर्तुं शक्नुमः, यत् अद्य आरभ्य अहं संस्कृतस्य कार्यं करिष्यामि, नूतनं प्रयोगं करिष्यामि, संस्कृताय मम अहं जीवनं समर्पयामि, समयं प्रयच्छामि, एवं वयं सङ्कल्पं कर्तुं शक्नुमः। अनन्तरं गतदिने इत्युक्ते अस्माकं संस्कृतदिवसस्य दिवसात् पूर्वं वयं यत्किमपि कृतवन्तः, एकवर्षं पर्यन्तं वा इतोपि यत्किमपि कृतवन्तः, तस्य एकवारं सिंहावलोकनं कर्तुं शक्नुमः। अहं किं किं कृतवान् तस्य सूचीं कुर्मः, कुत्र मम दोषः आसीत्, कुत्र लोपः आसीत्, इतोपि कर्तुं शक्नोमि वा, तत्र संशोधननिमित्तं पुनः चिन्तनं कर्तुं शक्नुमः। एतत् वैयक्तिकरूपेण वयं कर्तुं शक्नुमः।
इदानीं तु समयः लाक्डौन् कालः अस्ति इति कारणात् वयं गृहे एव बसामः, अतः अधिकाधिक वयम् अन्तर्जालस्य उपयोगं कृत्वा एतानि कार्याणि कर्तुं शक्नुमः। यदा एतादृशी समस्या न भवति तस्मिन् समये तु बहु किमपि कर्तुं शक्नोति। प्रचारपत्राणां वितरणम्, अस्माकं करपत्रवितरणं, धनसङ्ग्रहणं, संस्कृतपुस्तकानां विक्रयणं कश्चित् एकः अपि कर्तुं शक्नोति। इदानीं लाक्डौन् कारणेन वयम् अन्तर्जालद्वारा एतानि कार्याणि कुर्मः। तर्हि वैयक्तिकरूपेण एव प्रकारेण वयं कर्तुं शक्नुमः संस्कृतकार्याणि। आदिनं संस्कृतं पठामः, संस्कृतं किञ्चित् लिखामः, एतत् सर्वं वयं वैयक्तिकरूपेण कर्तुं शक्नुमः। नूतनजनैः सह सम्पर्कं साधयामः। इदानीम् अस्माकं समीपे दूरवाणी मध्ये मुखपुस्तकम् अस्ति, अस्माकं वाट्सप् अस्ति, बहूनि साधनानि सन्ति। तत्र बहुजनाः अस्माकं मित्ररूपेण भवन्ति। तत्र कश्चित् संस्कृतज्ञः स्यात्, कश्चित् न स्यात्, संस्कृत इतरजनः अपि तत्र भवति। अतः तेन सह वयं संस्कृतविषये किञ्चित् चर्चां कुर्मः। अहं संस्कृतकार्यकर्ता अस्मि, अहं संस्कृतकार्यं करोमि, भवान् अपि संस्कृतं वदतु, संस्कृतं सरलम् अस्ति, संस्कृतं सरलम् इति बोधनीयं, संस्कृतस्य सरलत्वं प्रतिपादनीयं। वैयक्तिकरूपेण वयम् एतादृशं कर्तुं शक्नुमः। द्वितीयं स्तरं यदि वयम् आगच्छामः तदा आगच्छति परिवारः। तर्हि संस्कृतकार्यं मम, अनन्तरं संस्कृतकार्यं परिवारस्य इति वयं चिन्तयितुं शक्नुमः। तर्हि पारिवारिकस्तरे वा परिवारस्तरे वयं संस्कृतकार्यं किं कर्तुं शक्नुमः संस्कृतदिवसे इति चिन्तने प्रथमं तु अस्माकं गृहं यथा संस्कृतवातावरणयुक्तं भवतु तन्निमित्तं वयं किं किं कुर्मः। आदौ प्रातः एकं कलशस्थापनं कुर्मः, कर्तुं शक्नुमः। संस्कृतनाम्ना वयम् एकं कलशं स्थापयामः। कलशः वक्तुं शक्नुमः पवित्रतायाः सूचकः अस्ति, तस्य स्थापनं कुर्मः। अनन्तरं गृहे अस्माकं ये गृहजनाः सन्ति, गृहे ये सदस्याः सन्ति, प्रायतः यतोहि वयं संस्कृतकार्यं कुर्वन्तः स्मः इति कारणेन अस्माकं परिवारे अपि प्रभावः भवति। अतः परिवारजनान् निवेदयामः, वदामः अद्य वयं संस्कृतेन एव सम्भाषणं कुर्मः। अधिकं न जानीमः चेदपि यावत् अस्माकं ज्ञानमस्ति तावत् ज्ञानेन प्रयोगं कुर्मः। सर्वे यथा संस्कृतेन सम्भाषणं करिष्यन्ति तद्निमित्तं वयं प्रेरयामः। अनन्तरं गृहे प्रायतः वयं सर्वे सायंकाले, प्रातः तु सर्वे कार्येषु व्यस्ताः भवन्ति, सायंकाले भोजनात् प्राक् अथवा भोजन अनन्तरम् अपि कुत्र कुत्र परिवारस्य सर्वेपि सदस्याः एकत्र उपविशन्ति। यदा वयं तथा उपविशामः तस्मिन् समये संस्कृतगीतगानं कर्तुं शक्नुमः। संस्कृतस्य गीतं, संस्कृतेन बहूनि गीतानि सन्ति, तेषां गीतानां वयम् आवृत्तिं कर्तुं शक्नुमः। एकः कश्चित् गायति, अन्ये अनुगानं करिष्यन्ति, यथा एवं परिवारे वयं कर्तुं शक्नुमः। संस्कृतसन्ध्या इति गृहे संस्कृतेन अस्माकं सांस्कृतिककार्यक्रमः गृहे, प्रायतः सर्वे वयं गृहजनाः भवामः, लज्जा न भवति, अतः गृहे वयं संस्कृतसन्ध्या इति कार्यक्रमस्य आयोजनं कर्तुं शक्नुमः। परिवारेषु प्रायतः 10 जनाः, कुत्रचित् 20 जनाः सदस्याः भवन्ति एव, 5 जनाः भवन्ति चेदपि समस्या नास्ति। एवं प्रकारेण वयं स्तोत्रपाठं तदा कर्तुं शक्नुमः। इतोपि कश्चित् एकः संस्कृतविषये किञ्चित् वदिष्यति, संस्कृतस्य संरक्षणं कथं करणीयं, संस्कृतकार्ये अस्माकं कीदृशं योगदानं भवेत्, संस्कृतकार्याय अस्माकं दायित्वं किम्, एतत् सर्वं कश्चित् सरलरूपेण संस्कृतेन वदिष्यति। एवं परिवारे संस्कृतदिवसस्य पालनं वयं कर्तुं शक्नुमः। गृहस्य साजसज्जां कर्तुं शक्नुमः, तोरणं स्थापनं कर्तुं शक्नुमः, आम्रपत्राणि वयं यथा उत्सवदिनेषु स्थापयामः तथैव कर्तुं शक्नुमः। अस्माकं भिन्नभिन्नस्थानेषु यथा इदानीं पश्चिमोत्कले किं भवति, नवान्नपर्व इति प्रसिद्धपर्व भवति, पूर्वोत्कले रजापर्व तथा भवति। सर्वत्र देशे भिन्नभिन्नस्थानेषु भिन्नभिन्नं उत्सवानाम् आयोजनं भवति। तस्मिन् उत्सवे यथा वयम् आनन्देन तस्य पालनं कुर्मः तथैव संस्कृतदिवसस्य पालनमपि गृहे कर्तुं शक्नुमः। गृहतः अग्रे किञ्चित् यदि वयं गच्छामः तदा आगच्छति अस्माकं ग्रामः। अस्माकं ग्रामः अपि संस्कृतग्रामः भवेत् इति अस्माकं योजना अस्ति।
अस्माकं चिन्तन अनुगुणम् अस्माकं ग्रामः संस्कृतग्रामः भवेत् अथवा वयम् अस्माकं ग्रामं संस्कृतग्रामं करिष्यामः इति अस्माकं कार्यकर्तॄणां चिन्तनं भवति। अस्माकं संस्कृतभारत्याः योजना वर्तते संस्कृतग्रामनिर्माणमिति। अतः तत् लक्ष्यं स्वीकृत्य वयं किं कर्तुं शक्नुमः, ग्रामे अपि सर्वेषां गृहस्य पुरतः कलशस्थापनविषये वक्तुं शक्नुमः। सर्वेपि रङ्गवल्लीं स्थापयित्वा कलशस्य स्थापनं करिष्यन्ति। अनन्तरं सर्वे गृहस्य पुरतः भवतु, कागदे लिखित्वा भवतु अथवा वर्णद्वारा लिखित्वा भवतु, संस्कृतदिवसस्य शुभकामना। संस्कृतदिवसस्य तस्मिन् रक्षाबन्धनमपि भवति, अतः संस्कृतदिवसस्य रक्षाबन्धनस्य च शुभकामना इति वयं लिखितुं शक्नुमः। तत्र प्रभावः आगच्छति। अतः तदनन्तरं ग्रामेषु अपि मन्दिराणि भवन्ति, तत्र अपि तोरणस्थापनं कर्तुं शक्नुमः। प्रातः गत्वा मन्दिरे संस्कृतनिमित्तं पूजां कर्तुं शक्नुमः। यतोहि मन्दिरेषु संस्कृतेन एव पूजनं भवति। मन्दिरात् संस्कृतं निष्कासयामः चेत् पुनः मन्दिरस्य परम्परा सम्यक् न भवति। अतः मन्दिरे सम्यक् परम्परां स्थापयितुं संस्कृतम् एव सहयोगं करोति। मन्दिरस्य संस्कृति संस्कृतेन एव जीविता भवति। अतः तत्र पूजकं वदामः, बोधयामः। अत्र प्रतिदिनं वयं संस्कृतस्य उपयोगं कुर्वन्तः स्मः। अद्य संस्कृतदिवसः अस्ति, अतः मन्दिरे संस्कृतनाम्ना एकं पूजनं कुर्मः, कलशं स्थापयामः, तोरणं स्थापयामः। एवं वयं कर्तुं शक्नुमः। कुत्रचित् यदि उत्तमः परिवेशः लभ्यते तत्र होमादिमपि कर्तुं शक्नुमः, यज्ञकार्यं कर्तुं शक्नुमः। संस्कृतदिवसम् उपलक्ष्य संस्कृतस्य सेवानिमित्तं, संस्कृतस्य उन्नतिनिमित्तं, संस्कृतकार्यनिमित्तम्। अनन्तरं वयं कर्तुं शक्नुमः भित्तिषु। ग्रामे प्रायतः भित्तयः भवन्ति बृहत् बृहत्, तत्र वयं सुभाषितवाक्यानि भवतु, ध्येयवाक्यानि भवतु अथवा शुभेच्छावाक्यानि भवतु, वयं लिखितुं शक्नुमः। वयम् इदानीं तादृशम् एकम् उद्देश्यं स्वीकृत्य ग्रामेषु संस्कृतम् इति अथवा ग्रामेषु संस्कृतलेखनम् इति कर्तुं शक्नुमः। स्थाने स्थाने यत्र इदानीं चिन्तयतु जलव्यवस्था अस्ति, जलं यतः जनाः आनयन्ति पातुं, पेयजलं लभ्यते ग्रामे, तत्र लिखितुं शक्नुमः जलस्य संरक्षणम् आवश्यकम्। इतोपि कुत्रचित् संस्कृतदिवसस्य हार्दाः शुभाशयाः, कुत्रचित् वसुधैव कुटुम्बकं, कुत्रचित् संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, पुनः कुत्रचित् लसतु संस्कृतं विश्वपोषकम्। एवं ध्येयवाक्यानि वयं लिखितुं शक्नुमः, घोषवाक्यानि लिखितुं शक्नुमः, ग्रामे शुभेच्छावाक्यानि लिखितुं शक्नुमः। चिन्तयतु एकः ग्रामः अस्ति, अस्माकं ग्रामे भवतां सर्वेषां स्वागतम्, अथवा अस्माकं संस्कृतग्रामे भवतां सर्वेषां स्वागतम्, अथवा अस्माकं ग्रामः संस्कृतदिवसस्य शुभेच्छां करोति। एवं वयं वाक्यानि लिखितुं शक्नुमः। अत्र अधिकः श्रमः न आवश्यकः। वयं यः कोऽपि इच्छति कर्तुं शक्नुमः। ग्रामस्य यः प्रमुखः जनः भवति तं किञ्चित् उक्त्वा, तं किञ्चित् पृष्ट्वा बोधयित्वा, तस्य अनुमतिं नीत्वा, एतादृशकार्येषु अनुमतिः लभ्यते एव, ते प्रीताः अपि भवन्ति। अनुमतिं यदा लभ्यते तदा गत्वा एतादृशं कार्यं कर्तुं शक्नुमः। कश्चित् लेखकः भवति, लेखकम् आनयामः, तं वदामः किं किं लेखनीयम् इति। ग्रामे अपि प्रायतः लेखकाः भवन्ति, तेषां वयम् उपयोगं कर्तुं शक्नुमः। अतः ग्रामस्तरे एवं वयं कर्तुं शक्नुमः। ग्रामेषु इदानीं समयः किञ्चित् प्रतिकूलः अस्ति, अनुकूलसमये तु बहु किमपि वयं कर्तुं शक्नुमः, वयं कुर्मः अपि। संस्कृतसप्ताह अवसरे, संस्कृतदिवस अवसरे किं किं कुर्मः, ग्रामे प्रतियोगिताः, स्पर्धाः, महिलानाम् अनन्तरं बालानां, ज्येष्ठानां वयं प्रतियोगिताः कुर्मः। महिलानां कृते रङ्गवल्ली प्रतियोगिता कर्तुं शक्यते। इदानीं किञ्चित् कष्टं भवति, परन्तु अन्तर्जालद्वारा अपि वयं कर्तुं शक्नुमः। ग्रामे याः महिलाः सन्ति वयं वक्तुं शक्नुमः, भवत्यः रङ्गवल्लीं निर्मान्तु, वयम् अनन्तरम् आगत्य निरीक्षणं कुर्मः, एवं कर्तुं शक्नुमः। ततः किञ्चित् अग्रे वयं यदि गच्छामः तालूक् स्तरे, तत्र अपि इतोपि सम्यक् कार्यं कर्तुं शक्नुमः। तालूके ये जनप्रतिनिधयः भवन्ति, राजनीतिकस्तरस्य भवन्तु अथवा सर्वकारीयस्तरे अपि ये जनप्रतिनिधयः भवन्ति, अथवा उच्चपदस्तरे ये सर्वकारीयकार्यकर्तारः सन्ति, तान् वयं गत्वा वक्तुं शक्नुमः,
अद्य संस्कृतदिवसः अस्ति। कृपया भवान् अस्माकं तालूक् मध्ये ये जनाः सन्ति तान् उद्दिश्य एकं वाक्यं वा वाक्यद्वयं शुभेच्छावाक्यं वदतु। वयं तद् वीडियो कृत्वा अथवा चित्रं स्वीकृत्य तद् आनीय सर्वत्र प्रसारयितुं शक्नुमः। ते वदन्ति यत् किं भवति, प्रभावः भवति। इदानीं चिन्तयन्तु, MLA भवतु अथवा कश्चित् MP, मन्त्रिणः अपि भवन्तु, ते यदा वदन्ति, यतोहि ते अस्माकं जनप्रतिनिधयः भवन्ति, अस्माकं नेतारः भवन्ति, ते यदा वदन्ति बहुजनाः तस्य अनुकरणं कुर्वन्ति, शृण्वन्ति। अतः निवेदयामः तान् यत् कृपया भवन्तः एवं वदन्तु। अद्य संस्कृतदिवसः अस्ति, अस्माकं देशः संस्कृते युक्तः अस्ति, संस्कृतम् अस्माकं देशस्य परिचयपत्रम् अस्ति, संस्कृतस्य संरक्षणम् अस्माकं सर्वेषां दायित्वम्। एवं किञ्चित् बोधयित्वा तान् वदामः, कृपया एकं वाक्यं वदन्तु, वयं चलचित्रं कुर्मः, तत्सर्वत्र प्रसारयामः। ते अपि प्रीताः भवन्ति, संस्कृतं वक्तुमपि तेषाम् उत्साहः आगच्छति। वयं लिखित्वा दद्मः, कदाचित् ते वक्तुं पूर्वं संस्कृतं न जानन्ति, अतः वयम् एकं वाक्यं लिखित्वा दद्मः, रक्षाबन्धनस्य अथवा रक्षाबन्धनस्य संस्कृतदिवसस्य च हार्दाः शुभाशयाः अथवा हार्दाः शुभकामनाः, एवम् एकं वाक्यं ते पठित्वा अपि वक्तुं शक्नुवन्ति अथवा प्रान्तीयभाषाद्वारा अपि वक्तुं शक्नुवन्ति। एवं कृत्वा वयम् आनयामः। इदानीम् अस्माकं तालूक् स्तरे तहसील्दारः भवति, अनन्तरं गोष्ठी उन्नयन अधिकारी भवति, शिक्षा विभागे गोष्ठी शिक्षा अधिकारी भवति। एवं ये अधिकारिणः भवन्ति अथवा अस्माकं स्थानीयस्तरे ये भिन्नभिन्न राजनैतिक गणस्य प्रतिनिधयः भवन्ति, तान् अपि वदामः। ते अपि एकं वाक्यं वदिष्यन्ति, तद् वयं रेकार्ड् कृत्वा आनयामः, चित्रं स्वीकृत्य आनयामः, अनन्तरं वयं तत्र अस्माकं सोशियल् मीडिया भवति यत् तत्र स्थापयामः, प्रेषयामः, बहुजनाः यथा पश्येयुः। एवं कर्तुं शक्नुमः। अनन्तरं एवमपि कर्तुं शक्नुमः यद् अस्माकं तालूक् मध्ये प्रमुखस्थानानि यानि भवन्ति, प्रसिद्धं मन्दिरं कुत्रचित् भवति, कुत्रचित् लोकयानस्थानकं भवति, यत्र प्रसिद्धं स्थानं, पुनः अस्माकं वदामः तद् गोष्ठी कार्यालयः भवति, अनन्तरं तहसील् कार्यालयः, यत्र बहु जनसम्मर्दः भवति, कोषागारः, बेङ्क्, तत्रापि जनसम्मर्दः भवति। तत्र प्रमुखस्थानेषु वयं फलकानि स्थापयामः, बेनर् यत् भवति, फ्लेक्स् बेनर्, तद् लिखित्वा तत्र संस्कृतदिवसस्य, अद्य संस्कृतदिवसः, अद्य विश्वसंस्कृतदिवसः, आविश्वे अद्य संस्कृतदिवसस्य पालनं भवति, संस्कृतदिवसस्य हार्दाः शुभाशयाः, अथवा संस्कृतभारती संस्कृतदिवसस्य शुभकामनां जनयति, वदति। एवं वयं कर्तुं शक्नुमः। तत्र बहु जनसम्मर्दः भवति, बहु तथा तादृशं स्थानमपि भवति यत्र सम्मर्दः भवति। आपणेषु अपि आपणस्य मुख्यद्वारः भवति, आपणः अपि निर्दिष्टस्थाने एव भवति। तत्र मुख्यद्वारे काम्प्लेक्स् इत्यादिकं भवति बहु सुस्थानेषु, तत्र यत्र मुख्यद्वारं भवति तत्र वयम् एकं फलकं स्थापयामः। अद्य संस्कृतदिवसः अस्ति, संस्कृतदिवसे सर्वेषां संस्कृतदिवसम् उपलक्ष्य सर्वेषां शुभकामना अथवा संस्कृतदिवसस्य शुभाशयाः। एवं वयम् उत्तमवाक्यानि लिखितुं शक्नुमः। मन्दिरेषु अपि, सर्वकारीयकार्यालयेषु, वित्तकोशेषु वयम् एतादृशं कर्तुं शक्नुमः। अग्रे यदि वयं गच्छामः, इतोपि एकः स्तरः आगच्छति, जनपदस्तरं। जनपदस्तरे वयं किं किं कर्तुं शक्नुमः? तत्रापि अस्माकं जनपदे प्रमुख अधिकारी भवति जिल्लापाल। पूर्वदिने गत्वा तेन सह मिलामः, वदामः, आदौ तस्मै एकं पत्रं दद्मः, यदेकं अभिनन्दनपत्रं, यत् तत्र लिखितं भविष्यति, महोदयः अद्य संस्कृतदिवसः अस्ति, संस्कृतदिवसस्य अभिनन्दनम्। एवं यदा वदामः सः अवश्यं प्रक्ष्यते। यदा पृच्छति वयं वदामः अद्य संस्कृतदिवसः अस्ति, महोदय कृपया भवान् अस्माकं जनपदे ये जनाः सन्ति तान् उद्दिश्य एकं वाक्यं भवान् कृपया वदतु, एकम् अभिनन्दनं वाक्यं वदतु सर्वेषां कृते, यद् संस्कृतदिवसस्य शुभकामना इति। सः अवश्यं करिष्यति। तद् वयम् एकं चलचित्रं कृत्वा अथवा चित्रं नीत्वा तद् सर्वत्र प्रसारयितुं शक्नुमः। अनन्तरम् अस्माकं जनपदे ये
वार्ताहरः भवन्ति, संवादपत्रस्य ये अधिकारिणः भवन्ति वार्ताहरः, तानपि वयं वक्तुं शक्नुमः। कृपया अद्य वार्तापत्रे अस्माकं संस्कृतदिवसस्य